Namaste devotees. Today we are listening to Lord Venkatesh mantra. This mantra destroys all types of severe sankat, that is bad situations, and removes the fear of enemies. The word used in the mantra is Shatru Bhite Pramuchyate. Listen to this mantra every day for at least 10 minutes. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. सङ्कटं निस्तरेत्तूर्णं शत्रुभीतेः प्रमुच्यते। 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 सङ्कटं निस्तरेत्तूर्णं शत्रुभीतेः प्रमुच्यते।